ॐ नमो भगवते वासुदेवाय श्रीमद्भागवतं द्वितीयस्कन्ध अथ सप्तमूध्याय ब्रह्मोवाच यत्रोद्यदक्षिदितलो धरणाय बिभ्र क्रौडीं तनुं सकलयज्ञमयीम् अनन्द अन्धर्मकार्णव उभागमादिदैत्यम् तं तं श्रयात्रिमिव भज्रधरोदधार जादो रुजेरजनय सुयमान् सुयज्ञ आगुधिसूनुरमरान् अथ दक्षिणायां लोकत्रयस्य महदी महरत्यतार्थिं सोऽयं भुवेन मनुना हरित्यनुक्ता यज्ञे च कर्दमगृहे धिजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे पूजेययात्मशमलं अस्मिन् विधूय कबिलस्य गतिं प्रभेदे अक्रेरबध्यमभिकांशद आहतुष्ठो दत्तो मयाहमिदि यद्भगवान् स दत्ता यत्पादपङ्गजपरागपवित्रदेहा योगर्द्धि मा भुरुभयीं यदुहैकयाध्या तप्तं तपोविविधलोगसि सृक्षयामि आधौ सनः स्वदपसः सदुःसनोऽभूत् प्राकल्पसम्भवविनष्टमिहात्मतत्त्वं सम्यक् जगादमुनयो यद चक्षतात्मन् धर्मस्य दक्षदुहितनिष्ठमूर्ध्यां नारायणो नर इति स्वदभः प्रभावतो नियमावलोभम् देव्यस्त्वनङ्गं न सेगु कामं दहन्ति कृदिनो ननुरोष रोषदृष्ट्या रोषं दघन्धमुदतेन दघन् दघन्द्यसख्यं सोऽयं यदन्तरमलं प्रविशन् बिबेति कामः कथं नु पुनर पुनरस्य मनः श्रयेदां पिद्ध सपत्न्युदिदपत्रिभिरन्दिराज्ञो बालोऽपि सन्नुभगदस्तपसेवनानि तस्मा अदातृभगतिं गृणते प्रसन्नो दिव्या स्तुवन्दिमुनयो यदुपज्यतस्तात् यद्वेनमुत्पदगदं द्विजवाक्यवज्र विपृष्टपौरुषभगं निरये पदन्तं प्राथोऽर्थितो जगदि पुत्रपदं च लेभे दुग्धा वसूनि वसुथा सकलानि येन वृषभ आस सुदेवी सूनूर्यो वै चचार समदृज्जडयोगचैर्यं यत्पारमहंस्य मृषय पदमामनन्धि स्वस्थ प्रशान्त परिमुक्तशङ्ख सत्रे ममास भगवान् गयशीरशाधो साक्षात्सयज्ञपुरुष तवनीयवर्ण छन्दो कन्दोमयो मखमयोगिल देवदात्मा वाजो बभू उरुषदिश्वसदोस्य नस्त मत्स्यो युकान्धसमये मनुनोपलब्ध क्षोणीमयो निखिलजीवनिकायकेद विस्रंसिदानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरो दधौ अमरधानव यूथपानाम् अमृतलब्धय आदिदेव पृष्ठेन कच्छ भवभूर्विदधारगोत्रं निद्राक्षणो त्रिपरिवर्त कषाणकण्डू त्रैविष्टपूरुभयहास नृसिंहरूपं कृत्वा भ्रमभ्रुगुडिदंष्ट्रकराळवक्त्रं दैत्येन्द्रमाशुगदयाभिपदन्दमाराधूरौ निबात्यभिततारनखैः स्फुरन्दम् अन्धः सरसि पदे गृहीतो ग्राहेण यूथपदिरम्बुजहस्त आर्त आहेदमादिपुरुषाखिल लोकनाथ तीर्थस्रवश्रवणमङ्गलनामधेयम् श्रुत्वा हरिस्तमरणार्थिनमप्रमेयच्छक्रायुध पदकराज चक्रेण नक्रवदनं विनिपाट्य तस्मात् अस्ते प्रगृह्य भगवान् कृपयो जहारां ज्यायान् गुणैरवरजोऽप्यधिते सुधानां लोकान् विचक्रमयिमान् यथाधियज्ञमां वामनेन जगृहे त्रिपदच्छलेन याञ्चामृदे परिचरन् प्रभुभिर्नचाल्य नार्थो बलेरयमुरुक्रमपादसौजमाभशिका धृतवधो विबुधाधिपत्यं यो वैप्रतिश्रुतमृदेन चिकीर्ष धन्यदात्मानमङ्ग शिरसा हरयेभिरें तुभ्यं च नारदभृशं भगवान् विवृद्धभावेन साधु परितुष्ट योगं ज्ञानं च भागवतमात्मसदत्वदीपं यद्वासुदेवशरणाविदुरञ्जसैव चक्रं च दिक्षविहदं दशसु स्वतेजो मन्योन्दरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमं व्यदधात् स्वकीर्तिं सत्ये त्रि पृष्ट उशदीं प्रदयंश्चरित्रै दन्यश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुनरुजां रुज आशुहन्ति यज्ञे च भागमृतायुरवा वरुन्धा आयुश्च वेदमनुशास्त्यवदीर्यलोके याय विधिनो महात्मा ब्रह्मद्रुगुत्सिरपदवनिकण्डकमुग्रवीर्य स्त्रि सप्तकृद्वरुधारपरस्वधेन अस्मत्प्रसाद सुमुख कलया कलेश इक्ष्वागुवंश अवधीर्य तिष्ठन्वनं सदयिदानुज आविवेश यस्मिन् विरुध्य दशकण्ठर आर्तिमार्च यस्माअुधधिरूढभयाङ्गवेभो मार्गं सपद्यरिपुरं हरवज्जिदक्षो दूरे सुहृन्मदितरोष सु तादप्यमानमगरोरगनक्रचक्र वक्षस्तरस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बिद कगुब्जुष ऊटहासं सद्योसुभिस्सख वने विने्यदिर्विस्फुर्जितैर्धनुष उच्चरदुद्धिसैन्यम् भूमे सुरेतरवरूथविमर्थिताया क्लेशव्ययाय कलयासिदकृष्णकेश जाद करिष्यति जनानुपलक्ष्यमार्ग कर्माणि चात्ममहिमो बनिबन्धनानि तोकेन जीवहरणं यदु लूकिया त्रैमासिकस्य च पदा सगडोपवृत्था यद्रिङ्गदान्तरथ जगदेन प्रजे प्रजपशून् विषतो य पीथान् पालां त्वजीवयदनुग्रह दृष्ट्य वृष्ट्या तच्छुद्धयेदि विषवीर्यबिलोलजिह्वम् उच्चाडयिष्यदुरगं विहरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निसि निःसयानम् दावाग्निना सुजीवने परिदह्यमाने इन् उन्ेष्यति व्रजमदो वसिद्धान्तकालं नेत्रे पिथाय सबलो नुन्दममुष्यमाता सुल्भं सुदस्य न तु तत्तदमुष्यमादि यदृम्बदोऽस्य वदने भुवना निगोभि सम्भीष्य शकितमना प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयात् वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अन्ध्यापृतं निशिशयानमधिश्रमेण लोकं विकुण्डमुपनेष्यति गोकुलं स्म गोपैर्मखे गोपैर्मखे प्रदिहदे व्रजविप्लवाय देवेऽपि वर्षति पशून् कृपया रिरक्षु धर्तो सप्तदिनानि सप्तैक अनखैकगरे सलीलं क्रीडन् वने निशि निशाकरश्मिगौर्यां रासोन्मुखकलपदायदमूर्च्छितेन उद्दीपितस्मररुचां व्रजभृद्वधूनां कर्तुर्हरिष्यति शिरोद्धनदानुगस्य एच प्रलम्बखर दर्दुरकेशरिष्टमल्लेभकंसयवन कुजपौण्ड्रगाढ्या अन्ये च साल्युकविबल्युलदन्तवक्त्रसप्तोषम्बरविधूरदरुक्मिमुख्या एवामृधे समितिशालिन गुरु कम्भोजमत्स्यगुरुकैकय सृजयाद्या यस्येन्द्रदर्शनमलं बलम पार्थ भीमव्याजा कुयेन व्याजा कुयेन हरिणा निलयम् तदीयम् कालेने मीलिददियाम अवमृष्यन्रूणां तोगायुषं निगमो बद भद दूरपार त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं विडपशो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निश्चितानां पूर्भिर्मयेन विहिताभिरदृश्यतुर्भि लोकान्ताधिविमोहमधिप्रलोभं वेषं विधाय बहुभाष्यद औपधर्म्यं यह्यालयेष्वभिस्तनाम् सदां न हरे कदा स्युः पाखण्डिनो द्विजना वृषला नृदेवा स्वाखा सुधा वषडिति स्म शिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोह मृषयो न वये प्रदेशा स्थाने च धर्ममघमन्यमरावनीषा नन्दे अन्धे त्वधर्महरमन्युवशा सुराध्या मायाभिभूतय इमा पुरुषक्तिभाजागणनां विष्णोर्नुवीर्यगणनां कदमूर्खदीह यः पार्थिवाण्यभिकविर्विममे रजांसि यः कम्बयः स्वरहसाखलदातृपृष्ठं यस्मातृसाम्यसदनादुरुकम्बयानं नान्दं विधाम्यह ममीमुनयोग्रजास्ते मायाबलस्य पुरुषस्य कुदोपरेये गायन् गुणान् दश सदानन आदिदेवशेषोऽधुनाभि समवस्य दिनास्य पारम् तेषां स एव भगवान् दययेदनन्दः सर्वात्मना श्रिदवदो यदि निर्व्यलीगं ते तुस्तरामधितरन्ति च देवमायां नैषामहमिति धी श्वश्रुगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवानद दैत्यवैद्य पत्नीमनोष च मनुश्च तदात्मजाश्च प्राचीनबर्हि ऋभुरङ्ग उदध्रुवश्च इक्ष्वाकुरैलमुजुकुन्दविदेहगाधीरघ्वम्बरीष सगरा गयनाहुषाध्या मान्त्रा त्रलर्क सदधन्योरुरन्दिदेव देवव्रतो बलिरमूर्धरयो दिलीबं सौभैजिदङ्गशिबिदेवलपिप्पलादसारस्वदोधव पराशरभूरिशेना येने विभीषणूमधुपेन्द्रदत्त पार्थाश्लिषेणविदुरस्रुतदेव वैद्या देवैविदन्ध्यधितरन्ति च देवमायां श्रीशूद्रहोणशबरा अभिपापजीवा यद्यद्भुतक्रमपरायणशीलशिक्षा स्तिजग्जना स्तिजग्जना अभि किमु श्रुतधारणया धारणाये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सस सद सदः परमात्मतत्त्वं शब्दो न यत्र पुरुकारगवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्झमानां तद्वै पदं भगवद परमस्य पुंसो रक्मेदि यद्विधुरजस्र सुखं विशोकं सदृग् नियम्ययदयोर्तहेति सदृङ्नियम्य यदयोगर्तेदिं नित्रमिन्द्र स्वराडिवनिपानगनित्रमिन्द्र श्रेयसामभिभुर्भगवान् यतोऽस्य भावः स्वभावविहितस्य सद प्रसिद्धि देहे विगमेनु विशीर्यमानी व्योमेव तत्र पुरुषो न विशीर्यतेज सोऽयं ते बिहिदस्ताद भगवान् विश्वभावना समासेन हरेनान्यत् अन्यस्मात् सदसज्जयेत् इदं भागवतं नाम यन्मे भगवदोदितं सङ्ग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवती नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति सङ्कल्प्य മായം വർണദോ മുഷ്യ ഈശ്വരസ്യു മോദ ശൃണ് നിത്യം മായയാത്മാ മായയാത്മാഹ്യതി ശ്രീഹരയേ നമ ഇതിഭവതേ മഹാപുരാണേ പാരമഹംസയാം സംഹിതയാം തൃതീയസ്കന്ധേ ബ്രഹ്മനാരദ സംവാ സപ്തമോധ്യ ഗോവിന്ദ ഗോവിന്ദ